आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि झा। आदौ मुख्याः वार्ताः। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अवोचत् यत् 27-2000 पूर्वं देशे 2 कोटितोप्यधिकाः कृषकाः जैविककृषौ सम्मिलिताः भविष्यन्ति। अद्य मिजोरमे एकलचरणीय विधानसभा निर्वाचनस्य छत्तीसगढ़े च प्रथमचरणीय विधानसभा निर्वाचनस्य नामाङ्कन प्रत्यावर्तनस्य अद्य अन्तिमः दिवसो वर्तते। निर्वाचनायोगेन मतदातॄणां शिक्षणाय जागरूकतार्थं च सञ्चारतन्त्रेभ्यः प्रविष्टयः आमन्त्रिताः सन्ति। प्रसिद्धस्य क्रिकेट क्रीडकस्य बिशन सिंह वेदिनः देहावसानं देहल्याम् अभवत्। सः 77 वर्षीयः आसीत्। अपि च अरबसागरीय क्षेत्रे अतिभीषण चक्रवातः तेज इति द्रुतगत्या प्रवर्धते। चक्रवातोऽयं विगत 6 होरासु प्रतिघण्टा 12 किलोमीटर वेगेन वायव्यदिशि गतः। अथ वार्ताः विशदीकृत्य। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अवोचत् यत् 27-2000 पूर्वं देशे 2 कोटितोप्यधिकाः कृषकाः जैविककृषौ सम्मिलिताः भविष्यन्ति। श्री शाहेन इदमपि प्रोक्तं यत् देशे बहवः कृषकाः साम्प्रतं जैविककृषिकार्यम् आरब्धवन्तः। सममेव कृषकाः अधिकमात्रया जैविकपदार्थान् उत्पादयेयुः, येन च तेषां प्रभूतो लाभो अपि सुनिश्चितः स्यात्। तदर्थं प्रशासनं कार्यरतो वर्तते। श्री शाहः अद्य नवदिल्ल्यां राष्ट्रिय सहकारी निर्यात लिमिटेड NCEL इत्यस्य संस्थाचिह्नस्य अन्तर्जालपटलस्य विवरणिकायाश्च विमोचनं कुर्वन् एतत् उक्तवान्। सहकारिता मन्त्रिणा प्रोक्तं यत् देशे जैविककृषेः प्रवर्धनाय नैके उपक्रमाः विहिताः सन्ति। अपि च केन्द्रप्रशासनस्य लक्ष्यं देशस्य सहकारी क्षेत्रं सुदृढं कर्तुं वर्तते। श्री शाहः अवोचत् यत् कृषि निर्यातस्य वर्धनं कृषकाणां सशक्तीकरणं च प्रशासनस्य उद्देश्यं वर्तते। अवसरेऽस्मिन् केन्द्रीय वाणिज्य मंत्री पीयूष गोयलः अवोचत् यत् G20 शिखर सम्मेलन समये प्रधानमन्त्रिणा नरेन्द्र मोदिना वैश्विक जैव ईंधन गठबन्धनस्य आरम्भः विहितः। सहैव भारतं गठबन्धनस्यास्य नेतृत्वमपि करोति। अद्य मिजोरमे एकलचरणीय विधानसभा निर्वाचनस्य छत्तीसगढ़े च प्रथमचरणीय विधानसभा निर्वाचनस्य नामाङ्कन प्रत्यावर्तनस्य अद्य अन्तिमः दिवसो वर्तते। मिजोरमे सर्वेषु 40 निर्वाचनक्षेत्रेषु, छत्तीसगढ़े च 90 निर्वाचनक्षेत्रेषु, 20 निर्वाचनक्षेत्रेषु अग्रिममासस्य 7 दिनाङ्के मतदानं भविष्यति। निर्वाचनायोगेन मतदातॄणां शिक्षणाय जागरूकतार्थं च सञ्चारतन्त्रेभ्यः प्रविष्टयः आमन्त्रिताः सन्ति। प्रविष्टि प्रेषणस्य अन्तिमा तिथिः दिसम्बर मासस्य 10 दिनाङ्को वर्तते। अस्मिन् जागरूकता विषये अभियाने सञ्चारतन्त्रीय पुरस्काराणामपि घोषणा आयोगेन करिष्यते। तत्र समाचारपत्रार्थं, दूरदर्शनार्थं, आकाशवाण्याश्च च कृते एकः पुरस्कारः प्रदास्यते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रसिद्धस्य क्रिकेट क्रीडकस्य बिशन सिंह वेदिनः देहावसानं देहल्याम् अभवत्। सः 77 वर्षीयः आसीत्। सप्ताहद्वय पूर्वमेव तस्य शल्यचिकित्सा अभवत्। तस्मात् सः नैकदिनेभ्यः चिकित्सालये आसीत्।
युवक्रीडामन्त्री अनुरागसिंहठाकुरः वेदिनः निधने शोकं प्राकटयत् अपि च अकथयत् यत् विशनसिंहवेदिनः भारतीय क्रिकेट् क्षेत्रे महत्त्वपूर्णं योगदानम् अस्ति, तच्च न विस्मर्तुं शक्यते। देव्याः दुर्गायाः महानवमी पूजोत्सवः अद्य अशेषे हि देशे पारम्परिक अनुष्ठानैः धार्मिक उत्साहेन च सह आमान्यते। शारदीय नवरात्रपर्वः न केवलं भारते एव अपितु प्रवासी भारतीयश्चापि हर्षोल्लासेन आचरन्ति। नवदिवसात्मकः पर्वोऽयं सश्रद्धं सभक्तिं सोत्साहेन च आमान्यते। उपराष्ट्रपति श्री जगदीप धनखडः दुर्गापूजा पर्वणः जनेभ्यः शुभकामनाः प्रदत्तवान्। तेनोदीरितं यत् अयं पर्वः असत्यस्योपरि सत्यस्य विजयत्वेन वर्तते। अरब सागरीय क्षेत्रे अतिभीषणचक्रवातः तेज इति द्रुतगत्या प्रवर्धते। चक्रवातोऽयं विगत 6 होरासु प्रतिघण्टा 12 किलोमीटर् वेगेन वायव्यदिशि गतः। भारतीय ऋतुविज्ञान विभागेन सूचितं यत् चक्रवातोऽयम् अक्टोबर् मासस्य 25 तिथौ यमन इत्यत्र अलगैदाः ओमानयोः सलालाः मध्ये गमिष्यति इति संभावना प्रकटिता। अग्रिमेषु 3 दिवसेषु नागालैंड, मणिपुर, मिजोरम, त्रिपुरा, ओडिशा, पश्चिमबंग इत्येतेषां तटीय जनपदेषु मध्यमवृष्टिः संभाव्यते। मत्स्यपालकानां कृते सूचना प्रदत्ता यत् ते पश्चिमबंगस्य समीपे अथ च तत्समीपस्थलेषु न गच्छन्तु इति। राष्ट्रिय राजधान्यां देहल्यां वायुगुणवत्ता अद्य 6,300 सञ्जाता। सा तु अतीव हानिप्रदा वर्तते। देहलीनगरस्य नैकानि स्थलानि सघनघूमयुक्तानि प्रातःकालाद् आरभ्य एव द्रष्टुं शक्यन्ते। तत्र निर्माणकार्यसम्बद्धसमवायाः प्रशासनेन संसूचिताः सन्ति यत् ते निर्माणक्षेत्रे वायुप्रदूषणनियन्त्रणाय उपायान् परिकल्पयन्तु। चीनदेशस्य हाङ्गझौ नगरे प्रचलिते चतुर्थ एशियाई पैराक्रीडायां भारतेन स्वाभियानस्य आरम्भे 12 पदकानि विजितानि, येषु 4 स्वर्णपदकानि, 5 रजतपदकानि, 3 कांस्यपदकानि सम्मिलितानि सन्ति। भारतेन एशियाई पैराक्रीडायां 17 क्रीडासु प्रतिभागिता विहिता। काश्मीरोपत्यकायाः बारामूला जनपदस्य उरी प्रभागे सुरक्षाबलैः आतङ्कवादीनाम् अवैधरूपेण बलात् प्रवेशः विफलीकृतः। श्रीनगरस्य रक्षाप्रवक्त्रा कथितं यत् नियन्त्रणरेखापारं केचन सशस्त्रान्तिकवादिनः भारतीयसीमायां प्रवेष्टुमिच्छन्ति स्म, परन्तु सावधानसुरक्षाकर्मिभिः तेषाम् अयं प्रयासः विफलीकृतः। तत्र परस्परं गुलिकाप्रहारादिकम् अपि सञ्जातम्। तस्मिन् 2 आतङ्कवादिनौ सैनिकैः व्यापादितौ। ICC पुरुष विश्वचषक क्रिकेट प्रतिस्पर्धायां गतरात्रौ धर्मशालायां HPCC इत्याख्ये क्रीडाङ्गणे भारतीय क्रिकेट दलेन न्यूजीलैंड दलं पराजितम्। अवसरेऽस्मिन् प्रधानमन्त्री श्री नरेन्द्र मोदी, गृहमन्त्री अमित शाहः च भारतीय क्रिकेट दलाय शुभकामनाः प्रदत्तवन्तौ। प्रधानमन्त्रिणा एकस्मिन् ट्वीट सन्देशे प्रोक्तं यत् भारतीय क्रीडकानां प्रयासः अनिर्वचनीयः, अद्भुतश्च आसीत् इति वार्ताः।